एकत्रिंशोऽध्यायः हयग्रीव उवाच अथ वापीत्रयादीनां कक्ष्याभेदान् प्रचक्ष्महे एषां श्रवणमात्रेण जायते श्रीमहोदयः सहस्रस्तम्भशालस्यान्तरे मारुतयोजने मनो नाम महाशालः सर्वरत्नविचित्रितः पूर्ववद्गोपुरद्वार कपाटार्गलसंयुतः तन्मध्यकक्ष्याभागस्तु सर्वाप्यमृतवापिका यत्पीत्वा योगिनः सिद्धा वज्रकाया महाबलाः भवन्ति पुरुषाः प्राज्ञास्तदेव हि रसायनम् वाप्यामृतमय्यां तु वर्तते तो यताङ्गतम् तद्गन्धाघ्राणमात्रेण सिद्धिकान्तापतिर्भवेत् अस्पृशन्नपि विन्ध्यारे पुरुषः क्षीणकल्मषः उभयोः शालयोः पार्श्वे सुधावापि तटद्वये अर्धक्रोशसमायामा अन्याः सर्वाश्च वापिकाः चतुर्योजनदूरं तु तलं तस्या जलान्तरे सोपानावलयस्तस्या नानारत्नविचित्रिताः स्वर्णवर्णा रत्नवर्णास्तस्यां हंसाश्च सारसाः आस्फोट्यते तटद्वन्द्वतरङ्गैर्मन्दचञ्चलैः पक्षिणस्तज्जलं पीत्वा रसायनमयं नवम् अजरामरतां प्राप्तास्तत्र विन्ध्यनिषूदन सदा कूजितलक्षेण तत्र कारण्डवद्विजाः जपन्ति ललिता देव्या मन्त्रमेव महत्तरं परितो वापिकाचक्र परिवेषणभूयसा न तत्र गन्तुमार्गोऽस्ति नौकावाहनमन्तरा आज्ञया केवलं तत्र मन्त्रिणी दण्डनाथयोः तारा नाम महाशक्तिर्वर्तते तोरणेश्वरी बह्व्यस्तत्रोत्पलश्यामास्तारायाः परिचारिकाः रत्ननौकासहस्रेण खेलन्त्यो सरसी जले अपरं पारमायान्ति पुनर्यान्ति परं तटं वीणा वेणुमृदङ्गादि वादयन्त्यो मुहुर्मुहुः कोटिशस्तत्र ताराया नाविक्यो नवयौवनाः मुहुर्गायन्ति नृत्यन्ति देव्याः पुण्यतमं यशः अरित्रपाणयः काश्चित् काश्चिच्छूगाम्बुपाणयः पिबन्त्यस्तत्सुधातोऽयं सञ्चरन्त्यस्तरीशतैः तासां नौकावाहिकानां शक्तीनां श्यामलत्विषां प्रधानभूता ताराम्बा जलौघशमनक्षमा आज्ञां विना तयोस्तारा मन्त्रिणी दण्डधारयोः त्रिनेत्रस्यापि नोदत्ते वापिकाम्भसि सन्तरम् गायन्तीनां चलन्तीनां नौकाभिर्मणिचारुभिः महाराज्ञी महौदार्यं पतन्तीनां पदे पदे पिबन्तीनां मधुभृशं माणिक्यचषकोदरैः प्रतिनौकं मणिगृहे वसन्तीनां मनोहरे तारातरणिशक्तीनां समवायोऽतिसुन्दरः काश्चिन्नौकाः सुवर्णाढ्याः काश्चिद्रत्नकृता मुने मकराकारमापन्नाः काश्चिन्नौका मृगाननाः काश्चित्सिंहासनानावः काश्चिद्दन्तावलाननाः इत्थं विचित्ररूपाभिर्नौकाभिः परिवेष्टिता
ताराम्बा महतीं नौकाम् अधिगम्य विराजते। अनुलोम विलोमाभ्याम् सञ्चारं वापिकाजले तन्वाना सततं तारा कक्ष्यामेनां हिरक्षति। मनः शालस्यान्तराले सप्तयोजनदूरतः बुद्धिशाल इति ख्यातः चतुर्योजनमुच्छ्रितः। तन्मध्यकक्ष्याभागेऽस्ति सर्वाप्यानन्दवापिका तत्र दिव्यं महामद्यं बकुलामोदमेदुरं प्रतप्तकनकच्छायां तज्जलत्वेन वर्तते। आनन्दवापिका गाढाः पूर्ववत्परिकीर्तिताः सोपानादिक्रमश्चैव पक्षिणास्तत्र पूर्ववत्। तत्रत्यं सलिलं मद्यं पायं पायं तटस्थिताः विहरन्ति मदोन्मत्ताः शक्तयो मदपाटलाः। साक्षाच्च वारुणी देवी तत्र नौकाधिनायिका यां सुधामालिनी माहुरमृतेश्वरीं सा तत्र मणिनौकास्थ शक्तिसेना समावृता ईषदालोकमात्रेण त्रैलोक्यमददायिनी। तरुणादित्यसङ्काशा मदारक्तकपोलभूः पारिजातप्रसूनस्र परिवीतकचाचिता वहन्ती मदिरापूर्णं चषकं लोलदुत्पलं पक्वं पिशितखण्डं च मणिपात्रे तथान्यके। वारुणीतरणिश्रेणी नायिका तत्र राजते साप्याज्ञयैव सर्वेषां मन्त्रिणी दण्डनाथयोः ददाति वापीतरणं त्रिनेत्रस्यापि नान्यथा। अथ बुद्धिमहाशालान्तरे मारुतयोजने अहङ्कारमहाशालः पूर्ववद्गोपुरान्वितः। तयोस्तु शालयोर्मध्ये कक्ष्याभूरखिला मुने विमर्शवापिका नाम सौषुम्णामृतरूपिणी। तन्महायोगिनामन्तर्मनो मारुतपूरितं सुषुम्णदण्डविवरे जागर्ति परमामृतं। तदेव तस्याः सलिलं वापिकायास्तपोधन पूर्ववत्तटसोपान पक्षिनौकाहिताः स्मृताः। तत्र नौकेश्वरी देवी कुरुकुल्लेति विश्रुता तमालश्यामलाकारा श्यामकञ्चुकधारिणी। नौकेश्वरीभिरन्याभिः स्वसमानाभिरावृता रत्नारित्रकरा नित्यम् उल्लसन्मदमांसला। परितो भ्राम्यति मुने मणिनौकाधिरोहिणी वापिका पयसा गाधा पूर्ववत्परिकीर्तिता। अहङ्कारस्य शालस्यान्तरे मारुतयोजने सूर्यबिम्बमहाशालश्चतुर्योजनमुच्छ्रितः। सूर्यस्यापि महानासीद् यदभूदरुणोदयः तन्मध्यकक्ष्या वसुधा खचिता कुरुविन्दकैः। तत्र बालातपोद्गारे ललिता परमेश्वरी अतितीव्रतपस्तप्त्वा सूर्यो लभत तां द्युतिम्। ग्रहराशिगणाः सर्वे नक्षत्राण्यपि तारकाः तेत्रेव हितपस्तप्त्वा लोकभासकताङ्गताः। मार्तण्डभैरवस्तत्र भिन्नो द्वादशधामुने शक्तिभिस्तैजसीभिश्च कोटिसङ्ख्याभिरन्वितः। महाप्रकाशरूपश्च मदारुणविलोचनः कङ्कोलतरुखण्डेषु
नित्यं क्रीडा रसोत्सुकः वर्तते विन्ध्यदर्पारे पारे यस्तन्मयस्थितः महाप्रकाशनाम्रास्ति तस्य शक्तिर्महीयसी चक्षुष्मत्यपरा शक्तिश्छाया देवी परा स्मृता इत्थं तिसृभिरिष्टाभिः शक्तिभिः परिवारितः ललिताया महेशान्या सदा विद्या हृदा जपन् तद्भक्तानामिन्द्रियाणि भास्वराणि प्रकाशयन् बहिरन्तस्तमोजालं समूलमवमर्दयन् तत्र बालातपोद्गारे भाति मार्तण्डभैरवः सूर्यबिम्बमहाशालान्तरे मारुतयोजने चन्द्रबिम्बमयः शालश्चतुर्योजनमुच्छ्रितः पूर्ववद्गोपुरद्वार कपाटार्गलसंयुतः तन्मध्यभूः समस्तापि चन्द्रिकाद्वारमुच्यते तत्रैव चन्द्रिकाद्वारे तपस्तप्त्वा सुदारुणम् अत्रिनेत्रसमुत्पन्नश्चन्द्रमाः कान्तिमाययौ अत्र श्रीसोमनाथाख्यो वर्तते निर्मलाकृतिः देवस्त्रैलोक्यतिमिर ध्वंसी संसारवर्तकः पिबञ्चशकसम्पूर्णम् निर्मलं चन्द्रिकामृतं सप्तविंशतिनक्षत्र शक्तिभिः परिवारितः सदा पूर्णनिजाकारो निष्कलङ्को निजाकृतिः तत्रैव चन्द्रिकाद्वारे वर्तते भगवान् शशी ललिताया जपैर्ध्यानैः स्तोत्रैः पूजाशतैरपि अश्विन्यादियुतस्तत्र कालं नयति चन्द्रमाः अन्याश्च शक्तयस्तारा नामधेयाः सहस्रशः सन्ति तस्यैव निकटे सा कक्षा तत्प्रपूरिता अथ चन्द्रस्य शालस्यान्तरे मारुतयोजने शृङ्गारो नाम शालोऽस्ति चतुर्योजनमुच्छ्रितः शृङ्गारागाररूपैस्तु कौस्तुभैरिव निर्मितः महाशृङ्गारपरिखा तन्मध्ये वसुधाखिला परिखावलये तत्र शृङ्गाररसपूरिते शृङ्गारशक्तयः सन्ति नानाभूषणभासुराः तत्र नौकासहस्रेण सञ्चरन्त्यो मदोद्धताः उपासते सदा सत्तं नौकास्थं कुसुमायुधं स तु सम्मोहयत्येव विश्वं सम्मोहनादिभिः विशिखैरखिलाल्लोकाल् ललिताज्ञावशं वदः तत्प्रभावेण सम्मूढा महापद्माटवीस्थलम् वनितुं शुद्धवेषाश्च ललिता भक्तिनिर्भराः सावधानेन मनसा यान्ति पद्माटवीस्थलम् न गन्तुं पारयत्येव सुरसिद्धनराः सुराः ब्रह्मविष्णुमहेशास्तु शुद्धचित्ताः स्वभावतः तदाज्ञया परञ्यान्ति महापद्माटवीस्थलम् संसारिणश्च रागान्धा बहुसङ्कल्पकल्पनाः महाकुलाश्च पुरुषा विकल्पज्ञानधूसराः प्रभूतरागगहनाः प्रौढव्यामोहदायिनीं महाशृङ्गारपरिखान् तरितुं न विचक्षणाः यस्मादजेयसौन्दर्यस् त्रैलोक्यजनमोहनः महाशृङ्गारपरिखाधिकारी वर्तते स्मरः तस्य सर्वमतिक्रम्य महतामपि मोहनं महापद्माटवीं गन्तुं
न कोऽपि भवति क्षमः। अथ शृङ्गारशालस्यान्तराले सप्तयोजने चिन्तामणिगृहं नाम चक्रराजमहालयः। तन्मध्यभूः समस्तापि परितो रत्नभूषिता महापद्माटवी नाम सर्वसौभाग्यदायिनी। शृङ्गाराख्या महाकाल पर्यन्तं गोपुरं मुने चतुर्दिक्ष्वप्येवमेव गोपुराणां व्यवस्थितिः। सर्वदिक्षुतदुक्तानि गोपुराणि शतं मुने, शालास्तु विंशतिः प्रोक्ताः पञ्चसङ्ख्याधिकाः शुभाः। सर्वेषामपि शालानां मूलं योजनसम्मितं पद्माटवीस्थलं वक्ष्ये सावधानो मुने शृणु। समस्तरत्नखचिते तत्र षड्योजनान्तरे परितस्थलपद्मानि महाकाण्डानि सन्ति वै। काण्डास्तु योजनायामा मृदुभिः कण्टकैर्वृताः, पत्राणि तालदशक मात्रायामानि सन्ति वै। केसराश्च सरोजानां पञ्चतालसमायताः, दशतालसमुन्नम्राः कर्णिकाः परिकीर्तिताः। अत्यन्तकोमलान्यत्र सदा विकसितानि च नवसौरभहृद्यानि विषङ्कटदलानि च। बहुशः सन्ति पद्मानि कोटीनामपि कोटिशः। महापद्माटवीकक्ष्या पूर्वभागे घटोद्भव क्रोशोन्नतो वह्निरूपो वर्तुलाकारसंस्थितः। अर्धयोजनविस्तारः कलाभिर्दशभिर्युतः, अर्घ्यपात्रमहाधारो वर्तते कुम्भसम्भवा। तदाधारस्य परितः शक्तयो दीप्तविग्रहाः, धूम्रार्चिः प्रमुखा भान्ति कलादशविभावसोः। दीप्ततारुण्यलक्ष्मीका नानालङ्कारभूषिताः, आधाररूपं श्रीमन्तं भगवन्तं हविर्भुजं। परिष्वज्यैव परितो वर्तन्ते मन्मथालसाः। धूम्रार्चिरुष्णाज्वलिनी ज्वालिनी विस्फुलिङ्गिनी, सुश्रीः सुरूपा कपिला हव्यकव्यवहेति च। एतादशकलाः प्रोक्ता वह्नेराधाररूपिणः। तत्राधारे स्थितो देवः पात्ररूपं समाश्रितः, सूर्यस्त्रिलोकीतिमिर प्रध्वंसप्रथितोदयः। सूर्यात्मकं तु तत्पात्रं सार्धयोजनमुन्नतं, योजनायामविस्तारं महाज्योतिः प्रकाशितम्। तत्पात्रात् परितः सक्त वपुषः पुत्रिका इव वर्तन्ते द्वादशकला अतिभास्वररोचिषः। तपिनी तापिनी धूम्रा मरीचिर्ज्वलिनी रुचिः, सुषुम्ना भोगदा विश्वा बोधिनी धारिणी क्षमा। तस्मिन् पात्रे परानन्द कारणं परमामृतं, सर्वौषधिरसाढ्यं च हृद्यसौरभसंयुतं। नीलोत्पलैश्च कह्लारैरम्लानैरतिसौरभैः, वास्यमानं सदा हृद्यं शीतलं लघुनिर्मलम्। चलद्वीचिशतोदारं ललिताभ्यर्चनोचितं, सदा शब्दायमानं च भासतेऽर्चनकारणम्। तदर्घ्यममृतं प्रोक्तं निशाकरकलामयं, तस्मिंस्तनीयसीर्नौका मणिक्लृप्ताः समास्थिताः। निशाकरकलाहृद्याः क्रीडन्ति नवयौवनाः।
अमृतामानदापूष्णा तुष्टिः पुष्टिरतिर्धृतिः शशिनी चन्द्रिका कान्तिर्ज्योत्स्ना श्रीः प्रीतिरङ्गदा पूर्णा पूर्णामृता चेति कलाः पीयूषरोचिषः नवयौवनसम्पूर्णाः सदा प्रहसिताननाः पुष्टिर्रिद्धि स्थितिर्मेधा कान्तिर्लक्ष्मीर्द्युतिर्धृतिः जरा सिद्धिरिति प्रोक्ताः क्रीडन्ति ब्रह्मणः कलाः स्थितिश्च पालिनी शान्तिश्चेश्वरी ततिकामिके वरदाह्लादिनी प्रीतिर्दीर्घा चेति हरेः कलाः तीक्ष्णा रौद्री भयानिद्रा तन्द्रा क्षुत्क्रोधिनी त्रपा उत्कारी मृत्युरप्येता रौद्र्यस्तत्र स्थिताः कलाः ईश्वरस्य कलाः पीताः श्वेताश्चैवारुणाः सिताः चतस्र एव प्रोक्तास्तु शङ्करस्य कला अथ निवृत्तिश्च प्रतिष्ठा च विद्या शान्तिस्तथैव च इन्दिरा दीपिका चैव रेचिका चैव मोचिका परा सूक्ष्मा च विन्ध्यारे तथा सूक्ष्मामृता कला ज्ञानामृता व्याधिनी च व्यापिनी व्योमरूपिका एतां षोडश सम्प्रोक्तास्तत्र क्रीडन्ति शक्तयः रुद्रनौका समारूढास्ततश्चेतश्च चञ्चलाः शक्तिरूपेण खेलन्ति तत्र विद्या सहस्रशः अर्घ्यसंशोधनार्थाय कल्पिताः परमेष्ठिना तदर्घ्यममृतं पीत्वा सदा माद्यन्ति शक्तयः महापद्माटवीवासा महाचक्रस्थिता अपि मुहुर्मुहुर्नवनवं मुहुश्चाबद्धसौरभं रत्नकुम्भसहस्रैश्च सुवर्णघटकोटिभिः आपूर्यापूर्य सततं तदर्घ्यममृतं महत् चिन्तामणिगृहस्थानां परिचारकशक्तयः अणिमादिकशक्तीनां अर्घ्ययन्ति महोद्धताः महापद्माटवीकक्ष्या पूर्वभागार्घ्यकल्पनम् इत्थं समीरितं पश्चात् तत्रान्यदपि कथ्यते इति श्रीब्रह्माण्डमहापुराणे उत्तरभागे हयग्रीवागस्त्यसंवादे ललितोपाख्याने महापद्माटव्यर्घ्यस्थापनकथनं नाम एकत्रिंशोऽध्यायः।